बहुदेवा मनुंसाच मंगलानि अचिन्तयं आकंकमाना सन्तानं ब्रूहि मंगलमुत्तमम् असेवनाच बालानं पंडितानं च सेवना पूजा च पूजनीयानं एतं मंगलमुत्तमम् अतिरूपदेशवासो च पुंबे च कतपुण्यता अंत सम्मापनिधि च एतं मंगलमुत्तमम् बाहुसञ्चञ्च सिंपञ्च विनयो च सुसिंकितो सुभाषिता च या वाचा एतं मंगलमुत्तमम् माता पितु उपन्थानं पुन्तदारंस संगहो अनाकुला च कम्मन्ता एतं मंगलमुत्तमम् दानं च धम्मचर्या च ज्ञातकानं च संगहो अनवञ्जानि कम्मानि एतं मंगलमुत्तमम् आरति विरति पापा मञ्जपाना च संयमो अप्पमादो च धम्मेषु एतं मंगलमुत्तमम् गारवो च निवातो च सन्तुन्ति च कथं युता कालेन धम्मश्रवणं एतं मंगलमुत्तमम् खन्ति च सोवचंसता समनानं च दंसनं कालेन धम्मसाकञ्च एतं मंगलमुत्तमम् तपोच ब्रह्मचर्यां च आर्यसञ्चान दंसनं निम्बान संचिकिरिया च एतं मंगलमुत्तमम् पुण्तं श्लोकधम्मी चिन्तं यंसन कंपति अशोकं विरजं केमं एतं मंगलमुत्तमम् एतादृशानि कन्वान सम्बन्तमपराजिता सम्बन्तसुन्तिं गच्छन्ति तं तेषां मंगलमुत्तमं एतेन सञ्चवञ्जेन होतु ते जयमङ्गलम् एतेन सञ्चवञ्जेन होतु ते जयमङ्गलम् एतेन सञ्चवञ्जेन होतु ते